नमो नमः। प्रिय शिष्ये कथमस्ति? सम्यक् अस्ति गुरुदेव। उत्तमम्। अहम् एकं प्रश्नं पृच्छामि, उत्तरं ददातु। आं गुरुदेव। हस्ते कति अङ्गुल्यः सन्ति? हस्ते पञ्च अङ्गुल्यः अस्ति। ते के? वदतु। ते अङ्गुष्ठः, तर्जनी, मध्यमा, अनामिका, कनिष्ठिका च। अति उत्तमम्। एकवारम् अङ्गुलीना परस्परं कलहः सम्पन्नः, जानन्ति किम्? गुरुदेव, किमर्थं कलहः सम्पन्नः? आम्, अहम् एकां कथां वदामि, उत्तरं कृपया शृण्वन्तु। आं गुरुदेव। सर्वे अङ्गुल्यः अहं श्रेष्ठः, अहं श्रेष्ठः, अहं राजा इति स्पर्धन्ति। ततः किम् अभवत् गुरुदेव? ते सर्वे न्यायार्थं न्यायाधीशस्य समीपे गतवन्तः। तत्र किम् अभवत् इति पश्यामः। आं गुरुदेव। अहमेव प्राप्नोमि, अहम् अङ्गीकरोमि।
अङ्गुलीनां कनिष्ठिका एव राज्ञी अस्ति. अस्तु शुभं भो. एषः स्नेहालुहुतातः अङ्गुष्ठः अङ्गुष्ठः निकटे निवसति मनुमाता तर्जनी तर्जनी ज्येष्ठा पुत्री तीर्थतमा मध्यमा मध्यमा तस्याः भगिनी मनोरमा अनामिका अनामिका कनिष्ठिका च अन्ते च कनिष्ठिका कनिष्ठिका हस्तकुटुम्बं मम पश्य हस्तकुटुम्बं मम पश्य हस्तद्वयेन प्रणमामि आशीर्वादं विन्दामि हस्तकुटुम्बं प्रणमामि आशीर्वादं विन्दामि आशीर्वादं विन्दामि आशीर्वादं विन्दामि. धन्यवादः.